सर्वेभ्यः नमो नमः। सुप्रभातम्। अद्य प्रभृति भरतमुनेः नाट्यशास्त्रं शृणुमः। भरतमुनेः नाट्यशास्त्रे प्रथमाध्याये मङ्गलाचरणम्। प्रणम्य शिरसा देवौ पितामहमहेश्वरौ नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदाहृतम्। समाप्तजप्यं वृतिनं स्वसुतैः परिवारितम् अनध्याये कदाचित्तु भरतं नाट्यकोविदम्। मुनयः पर्युपास्येन मात्रेय प्रमुखाः पुरा पप्रच्छुस्ते महात्मानो नियतेन्द्रियबुद्धयः। योऽयं भगवता सम्यग् ग्रथितो वेदसंहितः नाट्यवेदः कथं ब्रह्मन्युत्पन्नः कस्य वा कृते। कत्यङ्गः किं प्रमाणश्च प्रयोगश्चास्य कीदृशः। सर्वमेतत् यथा तत्त्वं भगवन् वक्तुमर्हसि। तेषां तु वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच ततो वाक्यं नाट्यवेदकथां प्रति। भवद्भिः शुचिभिर्भूत्वा तथा वहितमानसैः श्रूयतां नाट्यवेदस्य सम्भवो ब्रह्मनिर्मितः। पूर्वं कृतयुगे विप्राक् वृत्ते स्वायम्भुवेन्दरे त्रेतायुगेऽथ सम्प्राप्ते मनोर्वैवस्वतस्य तु। ग्राम्यधर्मप्रवृत्ते तु कामलोभवशं गते ईर्ष्या क्रोधादिसम्मूढे लोके सुखिदुःखिते। देवदानवगन्धर्व यक्षरक्षो महोरगैः जाम्बूद्वीपे समाक्रान्ते लोकपालप्रतिष्ठिते। महेन्द्रप्रमुखैर्देवैरुक्तः किल पितामहः क्रीडनीयगमिच्छामो दृश्यं श्रव्यं च यद्भवेत्। न वेदव्यवहारोऽयं संश्राव्यः शूद्रजातिषु तस्मात् सृजा परं वेदं पञ्चमं सार्ववर्णिकम्। एवमस्त्विदितानुक्त्वा देवराजं विसृज्य च सस्मार चतुरो वेदान् योगमास्थाय तत्त्ववित्। धर्म्यमर्थ्यं यशस्यं च सोपदेश्यं ससङ्ग्रहम् भविष्यतश्च लोकस्य सर्वकर्मानुदर्शकम्। सर्वशास्त्रार्थसम्पन्नं सर्वशिल्पप्रवर्तकम् नाट्याख्यं पञ्चमं वेदं सेतिहासं करोम्यहम्। एवं सङ्कल्प्य भगवान् सर्ववेदाननुस्मरन् नाट्यवेदं ततश्चक्रे चतुर्वेदाङ्गसम्भवम्। जग्राहपाठिमृग्वेदात् सामभ्यो गीतमेव च यजुर्वेदादभिनयान् रसानधर्वणादपि। वेदोपवेदैः सम्बद्धो नाट्यवेदो महात्मना। एवं भगवता सृष्टो ब्रह्मणा सर्ववेदिना। उत्पाद्य नाट्यवेदं तु ब्रह्मोवाच सुरेश्वरम्। इतिहासो मया सृष्टः ससुरेषु नियुज्यताम्। कुशला ये विदग्धाश्च प्रगल्भाश्च जितश्रमाः तेष्वयं नाट्यसज्ञो हि वेदः सङ्क्राम्यतां त्वया। तच्छ्रुत्वा भगवान् चक्रो ब्रह्मणा यदुदाहृतम्। प्राञ्जलिः प्रणतो भूत्वा प्रत्युवाच पितामहम्। ग्रहणे धारणे ज्ञाने प्रयोगे चास्य सत्तम। अशक्ता भगवन् देवा अयोग्या नाट्यकर्मणि। य इमे वेदगुह्यज्ञा ऋषयः संशितव्रताः एतेस्य ग्रहणे शक्ता प्रयोगे धारणे तथा। श्रुत्वा तु शक्रवचनं मामाहाम्बुजसम्भवः त्वं पुत्रशतसंयुक्तः प्रयोक्तास्य भवानख।
आज्ञापितो विदत्त्वाहं नाट्यवेदं पितामहात् पुत्रानध्यापयामास प्रयोगं चाभितत्त्वतः शाण्डिल्यं चैव वात्स्यं च कोहलं दत्तिलं तथा जटिलाम्बष्टकौ चैव तण्डुमग्निशिखं तथा सैन्धवं सपुलोमानं शाड्वलिं विपुलं तथा कपिञ्जलिं बादिरं च यमद्धूम्रायणौ तथा जम्बुध्वजं कागजङ्घं स्वर्णकं तापसं तथा कैदारिं शालिकर्णं च दीर्घगात्रं च शालिकम् कौत्सं ताण्डायनीं चैव पिङ्गलं चित्रकं तथा बन्धुलं भल्लकं चैव मुष्टिकं सैन्धवायनं तैतिलं भार्गवं चैव शुचिं बहुलमेव च अबुधं बुधसेनं च पाण्डुकर्णं सुकेरलं ऋजुकं मण्डकं चैव शम्बरं मञ्जुलं तथा मागधं सरलं चैव कर्तारं चोग्रमेव च तुषारं पार्षदं चैव गौतमं बादरायणं विशालं शबलं चैव सुनाभं मेषमेव च कालियं भ्रमरं चैव तथा पीठमुखं मुनिं नखकुट्टाश्मकुट्टौ च षट्पदं सोत्तमं तथा पादुकोपानहौ चैव श्रुतिं चाशस्वरं तथा अग्निकुण्डाद्यकुण्डौ च वितण्ड्यं ताण्ड्यमेव च कर्तराक्षं हिरण्याक्षं कुशलं दुस्सहं तथा लाजं भयानकं चैव बीभत्सं सविचक्षणं पुण्ड्राक्षं पुण्ड्रनासं च असितं सितमेव च विद्युज्जिह्वं महाजिह्वं शालङ्गायनमेव च श्यामायनं माढरं च लोहिताङ्गं तथैव च संवर्तकं पञ्चशिखं त्रिशिखं शिखमेव च शङ्खवर्णमुखं षण्डं शङ्कुकर्णमथापि च शक्रनेमिं गभस्तिं चाप्यं शुमालिं शठं तथा विद्युतं शादजङ्घं च रौद्रं वीरमथापि च पितामहाज्ञयास्माभिर्लोकस्य च गुणेप्सया प्रयोजितं पुत्रशतं यथा भूमिविभागशः यो यस्मिन् कर्मणि यथा योग्यस्तस्मिन् स योजितः भारतीं सात्वतीं चैव वृत्तिमारभटीं तथा समाश्रितः प्रयोगस्तु प्रयुक्तो वै मया द्विजाः परिगृह्य प्रणम्याथ ब्रह्मा विज्ञापितो मया अधाह मां सुरगुरुः कौशिकीमपि योजय यच्च तस्याक्षमं द्रव्यं तद्ब्रूहि द्विजसत्तम एवं तेनास्म्यभिहितः प्रत्युक्तश्च मया प्रभु दीयतां भगवन् द्रव्यं कैशिक्याः सम्प्रयोजकं नृत्ताङ्गहारसम्पन्ना रसभावक्रियात्मिका दृष्टा मया भगवतो नीलकण्ठस्य नृत्यतः कैशिकी श्लक्ष्णनैपथ्या शृङ्गाररससम्भवा अशक्या पुरुषैः सा तु प्रयोक्तुं स्त्रीजनादृते ततो सृजन्महातेजा मनसाप्सरसो विभुः नाट्यालङ्कारचतुराः प्रादान्मह्यं प्रयोगतः मञ्जुकेशीं सुकेशीं च मित्रकेशीं सुलोचनां सौदामिनीं देवदत्तां देवसेनां मनोरमां सुदतीं सुन्दरीं चैव विदग्धां विपुलां तथा सुमालां सन्ततिं चैव सुनन्दां सुमुखीं तथा मागधीमर्जुनीं चैव सरलां केरलां धृतीं नन्दां सपुष्कलां चैव कलभां चैव मे दतौ स्वादर्भाण्डनियुक्तस्तु
सह शिष्ये स्वयंभुवा नारदाद्याश्च गन्धर्वा गानयोगे नियोजिताः एवं नाट्यमिदं सम्यक् बुद्ध्वा सर्वैः सुतैः सह स्वातिनारदसंयुक्तो वेदाङ्गकारणम् उपस्थितोऽहं ब्रह्माणं प्रयोगार्थं कृताञ्जलिः नाट्यस्य ग्रहणं प्राप्तं ब्रूहि किं करवाण्यहम् एतत्तु वचनं श्रुत्वा प्रत्युवाच पितामहः महानयं प्रयोगस्य समयः प्रत्युपस्थितः अयं ध्वजमः श्रीमान् महेन्द्रस्य प्रवर्तते अत्रेदानीमयं वेदो नाट्यसज्ञः प्रयुज्यताम् ततस्तस्मिन् ध्वजमहे निहतासुरदानवे प्रहृष्टामरसङ्कीर्णे महेन्द्रविजयोत्सवे पूर्वं कृता मया नान्दी ह्याशीर्वचनसंयुता अष्टाङ्गपदसंयुक्ता विचित्रा वेदनिर्मिता तदन्तेऽनुकृतिर्बद्धा यथा दैत्यासुरैर्जिताः सम्भेदविद्रवकृता छेद्यभेद्या हवात्मिका ततो ब्रह्मादयो देवा प्रयोगपरितोषिताः प्रददुर्मत्सुतेभ्यस्तु सर्वोपकरणानि वै प्रीतस्तु प्रथमं शक्रो दत्तवान् स्वं ध्वजं शुभम् ब्रह्मा कुटिलकं चैव भृङ्गारं वरुणः शुभम् सूर्यश्छत्रं शिवः सिद्धिं वायुर्व्यजनमेव च विष्णुः सिंहासनं चैव कुबेरो मुकुटं तथा श्राव्यत्वं प्रेक्षणीयस्य ददौ देवी सरस्वती शेषा ये देवगन्धर्वा यक्षराक्षसपन्नगाः तस्मिन् सदस्यभिप्रेतान् नानाजातिगुणाश्रयान् अंशांशैर्भाषितं भावान् रसान् रूपं बलं तथा दत्तवन्तः प्रहृष्टास्ते मत्सुतेभ्यो दिवौकसः एवं प्रयोगे प्रारब्धे दैत्यदानवनाशने अभवन् क्षुभिता सर्वे दैत्या ये तत्र सङ्गताः विरूपाक्षपुरोगांश्च विघ्नान् प्रोत्साह्य ते ब्रुवन् न क्षमिष्यामहे नाट्यम् एतदागम्यतामिति ततस्तैरसुरैः सार्धं विघ्ना मायामुपाश्रिताः वाजश्चेष्टां स्मृतिं चैव स्तम्भयन्ति स्म नृत्यताम् तथा विध्वंसनं दृष्ट्वा सूत्रधारस्य देवरात् कस्मात् प्रयोगवैषम्यम् इत्युक्त्वा ध्यानमाविशत् अधा पश्यत् सदो विघ्नैः समन्तात् परिवारितम् सहेतरैः सूत्रधारं नष्टसज्ञं जडीकृतम् उद्धाय त्वरितं शक्रः गृहीत्वा ध्वजमुत्तमम् सर्वरत्नोज्ज्वलत्तनुः किञ्चिदुद्वृत्तलोचनः रङ्गपीठगतान् विघ्नान् असुरांश्चैव देवरात् जर्जरीकृतदेहांस्तान् अकरोज्जर्जरेण सह निहतेषु च सर्वेषु विघ्नेषु सह दानवैः सम्प्रहृष्यत्ततो वाक्यम् आहुः सर्वे दिवौकसः अहो प्रहरणं दिव्यम् इदमासादितं त्वया जर्जरीकृत सर्वाङ्गा येनैते दानवाः कृताः यस्मादनेन ते विघ्नाः सासुरा जर्जरीकृताः तस्मात् जर्जर एवेति नामतोऽयं भविष्यति शेषा ये चैव हिंसार्थम् उपयास्यन्ति हिंसकाः दृष्ट्वैव जर्जरं तेऽपि गमिष्यन्त्येवमेव तु एवमेवास्विदित्ततः शक्रः प्रोवाच तान् सुरान् रक्षाभूतश्च सर्वेषां भविष्यत्येष जर्जरः प्रयोगे प्रस्तुते ह्येवं स्वीते शक्रमहे पुनः
त्रासं सञ्जनयन्ति स्म विघ्नाः शेषास्तु नृत्यताम् दृष्ट्वा तेषां व्यवसितं दैत्यानां विप्रकारजम् उपस्थितोऽहं ब्रह्माणं सुतैः सर्वैः समन्वितः निश्चिता भगवन् विघ्ना नाट्यस्यास्य विनाशने अस्य रक्षाविधिः सम्यक् आज्ञापय सुरेश्वर ततश्च विश्वकर्माणं ब्रह्मोवाच प्रयत्नतः कुरु लक्षणसम्पन्नं नाट्यवेश्म महामते तदोचिरेण कालेन विश्वकर्मा महच्छुभं सर्वलक्षणसम्पन्नं कृत्वा नाट्यगृहं तु सः प्रोक्तवान् द्रुहिणं गत्वा सभायां तु कृताञ्जलिः सज्जं नाट्यगृहं देव तदवेक्षितुमर्हसि ततः सह महेन्द्रेण सुरैः सर्वैश्च सेतरैः आगतस्त्वरितो द्रष्टुं द्रुहिणो नाट्यमण्डपम् दृष्ट्वा नाट्यगृहं ब्रह्मा प्राह सर्वान् सुरांस्ततः अंशभागैर्भवद्भिस्तु रक्ष्योऽयं नाट्यमण्डपः रक्षणे मण्डपस्याथ विनियुक्तस्तु चन्द्रमाः लोकपालास्तथा दिक्षु विदिक्ष्वपि च मारुतः नेपथ्यभूमौ मित्रस्तु निक्षिप्तो वरुणोऽम्बरे वेदिकारक्षणे वह्निर्भाण्डे सर्वदिवौकसः वर्णाश्चत्वार एवाथ स्तम्भेषु विनियोजिताः आदित्याश्चैव रुद्राश्च स्थिताः स्तम्भान्तरेष्वथ धारणीष्वथ भूतानि शालास्वप्सरसस्तथा सर्ववेश्मसु यक्षिण्यो महीपृष्ठे महोदधिः द्वारशाला नियुक्तौ तु कृतान्तः काल एव च स्थापितौ द्वारपत्रेषु नागमुख्यो महाबलौ देहल्यां यमदण्डस्तु शूलं तस्योपरि स्थितं द्वारपालौ स्थितौ चोभौ नियतिर्मृत्युरेव च पार्श्वे च रङ्गपीठस्य महेन्द्रस्थितवान् स्वयं स्थापिता मत्तवारण्यां विद्युद्दैत्यनिषूदने स्तम्भेषु मत्तवारण्याः स्थापिताः परिपालने भूतयक्षपिशाचाश्च गुह्यकाश्च महाबलाः जर्जरे तु विनिक्षिप्तं वज्रं दैत्यनिबर्हणं तत्पर्वसु विनिक्षिप्ताः सुरेन्द्राह्यमितौजसः शिरः पर्वस्थितो ब्रह्मा द्वितीये शङ्करस्तथा तृतीये च स्थितो विष्णुश्चतुर्थे स्कन्द एव च पञ्चमे च महानागाः शेषवासुकितक्षकाः एवं विघ्नविनाशाय स्थापिता जर्जरे सुराः रङ्गपीठस्य मध्ये तु स्वयं ब्रह्मा प्रतिष्ठितः इष्ट्यर्थं रङ्गमध्ये तु क्रियते पुष्पमोक्षणं पातालवासिनी ये च यक्षगुह्यकपन्नगाः अधस्ताद्रङ्गपीठस्य रक्षणे ते नियोजिताः नायकं रक्षतीन्द्रस्तु नायिकां च सरस्वती विदूषकमथौङ्गारः शेषास्तु प्रकृतिर्हरः यान्येतानि नियुक्तानि देवतानि हरक्षणे एतान्येवाधिदेवानि भविष्यन्तीत्युवाच सः एतस्मिन्नन्तरे देवैः सर्वैरुक्तः पितामहः साम्ना तावदिमे विघ्नाः स्थाप्यन्तां वचसा त्वया पूर्वं सामप्रयोक्तव्यं द्वितीयं दानमेव च तयोरुपरि भेदस्तु ततो दण्डः प्रयुज्यते देवानां वचनं श्रुत्वा ब्रह्मा विघ्नानुवाचः कस्माद् भवन्तो नाट्यस्य विनाशाय समुद्धिताः
ब्रह्मणो वचनं श्रुत्वा विरूपाक्षो ब्रवीद्वचः दैत्यैर्विघ्नगणैः सार्धं सामपूर्वमिदं ततः योऽयं भगवता सृष्टो नाट्यवेदः सुरेच्छया प्रत्यादेशोऽयमस्माकं सुरार्थं भवता कृतः तन्नेतदेवं कर्तव्यं त्वया लोकपितामह यथा देवास्तथा दैत्यास्त्वत्तः सर्वे विनिर्गताः विघ्नानां वचनं श्रुत्वा ब्रह्मा वचनमब्रवीत् अलं वो मन्युना दैत्या विषादं त्यजतानघाः भवतां देवतानां च शुभाशुभविकल्पकः कर्मभावान्वयापेक्षी नाट्यवेदो मया कृतः नैकान्ततोऽत्र भवतां देवानां चानुभावनं त्रैलोक्यस्यास्य सर्वस्य नाट्यं भावानुकीर्तनं क्वचित् धर्मः क्वचित् क्रीडा क्वचिदर्थः क्वचित् श्रमः क्वचित् हास्यं क्वचित् युद्धं क्वचित् कामः क्वचित् वधः धर्मो धर्मप्रवृत्तानां कामः कामोपसेविनां निग्रहो दुर्विनीतानां विनीतानां दमक्रिया क्लीबानां धार्ष्ट्यकरणम् उत्साहः शूरमानिनाम् अबुधानां विबोधश्च वैदुष्यं विदुषामपि ईश्वराणां विलासश्च स्थैर्यं दुःखार्दितस्य च अर्धोपजीविनामर्थो धृतिरुद्विग्नचेतसां नानाभावोपसम्पन्नं नानावस्थान्तरात्मकं लोकवृत्तानुकरणं नाट्यमेतन्मया कृतम् उत्तमाधममध्यानां नराणां कर्म संश्रयं हितोपदेशजननं धृतिक्रीडा सुखादिकृत् दुःखार्तानां श्रमार्तानां शोकार्तानां तपस्विनां विश्रान्तिजननं काले नाट्यमेतद् भविष्यति धर्म्यं यशस्यमायुष्यं हितं बुद्धिविवर्धनं लोकोपदेशजननं नाट्यमेतद् भविष्यति न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला नासौ योगो न तत्कर्म नाट्येऽस्मिन् यन्न दृश्यते तन्नात्र मन्युः कर्तव्यो भवद्भिरमरान् प्रति सप्तद्वीपानुकरणं नाट्यमेतद् भविष्यति देवानामसुराणां च राज्ञामथ कुटुम्बिनां ब्रह्मर्षीणां च विज्ञेयं नाट्यं वृत्तान्तदर्शकम् योऽयं स्वभावो लोकस्य सुखदुःखसमन्वितः सोऽङ्गाद्यभिनयोपेतो नाट्यमित्यभिधीयते एतस्मिन्नन्तरे देवान् सर्वानाः पितामहः क्रियतामद्य विधिवद् यजनं नाट्यमण्डपे बलिप्रदानैर्होमैश्च मन्त्रौषधिसमन्वितैः भोज्यैर्भक्ष्यैश्च पानैश्च बलिः समुपकल्प्यताम् मर्त्यलोकगता सर्वे शुभां पूजामवाप्स्यथ अपूजयित्वा रङ्गत्तु नैव प्रेक्षां प्रवर्तयेत् अपूजयित्वा रङ्गं तु यः प्रेक्षां कल्पयिष्यति निष्फलं तस्य तज्ज्ञानं तिर्यग्योनिं च यास्यति यज्ञेन संविदं ह्येतद् रङ्गदैवतपूजनं तस्मात् सर्वप्रयत्नेन कर्तव्यं नाट्ययोक्तृभिः नर्तकोऽर्थपतिर्वापि यः पूजां न करिष्यति न कारयिष्यत्यन्यैर्वा प्राप्नोत्यपचयं तु सः यथा विधि यथा दृष्टं यस्तु पूजां करिष्यति स लप्स्यते शुभानर्थान्
स्वर्गलोकं च यास्यति। एवमुक्त्वा तु भगवान् द्रुहिणः सह दैवतैः रङ्गपूजां कुरुष्वेति मामेवं समचोदयत्। इति भरतमुनेः नाट्यशास्त्रस्य प्रथमोऽध्यायः समाप्तः। धन्यवादः।